पृष्ठ संख्या अठारह चतुर्थ हा पाठ हा। हास्य बाल कवि सम्मेलनम अव्यय प्रयोग इस चतुर्थ पाठ में अव्ययों का विशेष रूप से प्रयोग किया गया है संस्कृत व्याकरणशास्त्र में अव्यय का लक्षण है सदृशम त्रिषुलिंग सर्वासूच विभक्तिषु वचनेशु च सर्वेशन व्ययती तदव्ययम अर्थात सभी विभक्ति वचन और लिंग में जो बराबर रहे वह पद या शब्द अव्यय कहा जाता है जिसका व्यय नहीं होता है जैसे यथा उपरी यत्र तत्र कुत्र सर्वत्र इत्यादि तो आइए इस पाठ में हम आगे बाल हास्य कवि सम्मेलन का आनंद लेते हैं। विविध वेश भूषाधारिणा, चत्वारह बाल कवया हा मनचसे उपरी उपविश्टा हसंति। अधाहा श्रोतारहा हस्य कविता श्रवणाय उत्सुका हसंति कोला हलम कुरवंति चो अलम कोला अद्य परम हर्षस्य वसरा हा कवि सम्मेलने काव्यहन्तारः कालयापकाश्च भारतस्य हास्यकविधुरन्धराः समागताः सन्ति एहि करतलध्वनिना वयम् एतेषाम् स्वागतं कुर्मः गजाधरः सर्वेभ्यो अरसिकेभ्यो नमो नमः प्रथमं तावद् अहम् आधुनिकं वैद्यम् उद्दिश्य स्वकियं काव्यं श्रावयामि वैद्यराज नमस्तुभ्यं यमराज सहोदर यमस्तु हरति प्राणान वैद्यः प्राणान् धनानि च सर्वे उच्चैः हसन्ति पृष्ठ संख्या उन्नीस् कालान्तकः अरे वैद्यास्तु सर्वत्र परन्तु न ते मादृशाः कुशलाः जनसंख्या निवारणे ममापि काव्यमिदम् शृण्वन्तु भवन्तः चिताम् प्रज्वलिताम् दृष्ट्वा वैद्यो विस्मयमागतः नाहम् गतो न मे भ्राता कस्येदं हस्तलाघवम् सर्वे पुनः हसन्ति तुन्दिलः तुन्दस्य उपरि हस्तम् आवर्तयन् तुन्दिलोहं ममापि ममापिदं काव्यं श्रूयताम् जीवने धार्यताम् च परान्नम् प्राप्य दुर्बुद्धे मा शरीरे दयां कुरु परान्नं दुर्लभं लोके शरीराणि पुनः पुनः सर्वे पुनः अट्टहासं कुर्वन्ति चार्वाकः आम् आम् शरीरस्य पोषणम् सर्वथा उचितमेव यदि धनम् नास्ति तदा ऋणम् कृत्वा पिपास्ति कह पदार्थः एव भोक्तव्यः तथा कथयति चारवाक कवि हि यावद् जीवेत् सुखम् जी कृत्वा ग्रितम् पिपेत् श्रोता तर्हि ऋणस्य प्रत्यर्पणम् कथम् चार्वाकः श्रूयताम् मम अवशिष्टम् काव्यम् घृतम् पीत्वा श्रमम् कृत्वा ऋणम्पयेनः काव्यपाठश्रवणेन उत्प्रेरितः एकः बालकोऽपि आशुकवितां रचयति हासपूर्वकं च श्रावयति संख्या 20 बालकः श्रुयताम श्रुयताम भो ममापि काव्यम् गजाधरम् कविं चैव तुन्दिलम् भोज्यलोलुपम् कालान्तकम् तथा वैद्यम् काव्यं श्रावयित्वा ह ह इति कृत्वा हसति अन्ये चापि हसन्ति सर्वे गृहं गच्छन्ति